ॐ बन्धूकसाञ्चन निभम् रुचिरक्षमालाम् पाशाङ्कुशौ च वरदाम् निजबाहुदण्डैः बिभ्राणमिन्दुशकलाभरणम् त्रिनेत्रम् अर्धाम्बिकेशमनिशम् वपुराश्रयामि राजोवाच विचित्रमिदमाख्यातम् भगवन् भवता मम देव्याश्चरितमाहात्म्यम् रक्तबीजवधाश्रितम् भूयश्चेच्छाव्यहम् श्रोतुम् रक्तबीजे निपातिते चकार शुम्भो यत्कर्म निशुम्भश्चातिकोपनः ऋषिरुवाच चकार कोपमतुलम् रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाहवे हन्यमानम् महासैन्यम् विलोक्यामर्षमुद्वहन् अभ्यधावन्निशुम्भोऽथ मुख्ययासुरसेनया तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्तष्टौष्टपुषा क्रुद्धाः हन्तुम् देवीमुपाययुः आजगाम महावीर्यः शुम्भो विश्वबलैर्मृतः निहन्तुम् चण्डिकाम् कोपात् कृत्वा युद्धम् तु मातृभिः ततो युद्धमतीवासीत् देव्या शुम्भनिशुम्भयोः शरवर्षमतीवोग्रम् मेघयोरिव वर्षतोः शिच्छेदास्ताञ्चरांस्ताभ्याम् चण्डिकाश्वशरोत्करैः ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरम् निशुम्भो निशितम् खड्गम् चर्म चादाय सुप्रभम् पताडयन्मूर्ध्नि सिंहम् देव्या वाहनमुत्तमम् ताडिते वाहने देवि क्षुरप्रेणासिमुत्तमम् निशुम्भस्याशुचिच्छेद चर्म चाप्यष्टचन्द्रकम् छिन्ने चर्मणि खड्गे च शक्तिम् चिक्षेपसोऽसुरः सामप्यस्य द्विधा चक्रे चक्रेणाभिमुखागता कोपाद्मातो निशुम्भोऽथ शूलम् जग्राहदानवः आयातम् मुष्टिपातेन देवी तच्चाप्यचूर्णयत् आविद्याथ गदाम् सोऽपि चिक्षेप चण्डिकाम् प्रति सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता ततः परशुहस्तम् तम् आयान्तम् दैत्यपुङ्गवम् आगत्य देवी बाणौघैः अपातयत भूतले तस्मिन्निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतीव सङ्क्रुद्धः प्रययौ हन्तुमम्बिकाम् सरदस्तस्तथाच्युच्चैः गृहीत परमायुधैः भुजैरष्टाभिरतुलैः व्याप्याशेषम् बभौ नभः तमायान्तम् समालोक्य देवी शङ्खमवादयत् जाशब्दम् चापि धनुषः चकारातीव दुःसहम् पूरयामास ककुभो निजघण्टास्वरेण च समस्तदैत्यसैन्यानाम् तेजोवधविधायिना ततः सिंहो महानादैः
याजिते भमसामदैः पूरयामास गगनम् गाम् तथोपदिशो दश ततः काली समुत्पत्य गगनम् क्ष्मामताडयत् कराभ्याम् तन्निनादेन प्राक्स्वनास्तेति रोहिताः अत्रटः समशिवम् शिवदूती चकारः तैः शब्दैरसुरास्त्रेषु शुम्भक्कोपम् परम् ययौ दुरात्मन् तिष्ठतिष्ठेति व्याजहाराम्बिकायः तदा जयत्यभिहितम् देवैराकाश संस्थितैः शुम्भेनागत्य या शक्तिः मुक्ता ज्वालातिभीषण आयान्तीवन्निकूटाभ सा निरस्ता महोल्कय सिंहनादेन शुम्भस्य व्याप्तम् लोकत्रयान्तरम् निर्घात निःस्वनो घोरो जितवान् अवनीपते शुम्भमुक्तान् शरान् देवि शुम्भस्तत्प्रहितान् शरान् चिच्छेदस्वशरैरुग्रैः शतशोध सहस्रशः ततः सा चण्डिका क्रुद्धा शूलेनाभिजगानतम् स तदाभिहतो भूमौ मूर्छितो निपपातः ततो निशुम्भः सम्प्राप्य चेतनामात्तकार्मुकः आजघानशरैर्देवी कालीम् केसरिणम् तथा पुनश्च कृत्वा बाहूनाम् अयुतम् तनुजेश्वरः चक्रायुधेन दितिजः छादयामास चण्डिकाम् ततो भगवती क्रुद्धा दुर्गा दुर्गार्तिनाशिनी चिच्छेदतानि चक्राणि स्वशरैसायकांश्च तान् ततो दिशुम्भो वेगेन गदामादाय चण्डिकाम् अभ्यदावत वैगन्तुम् दैत्यसेना समावृतः तस्यापतत एवाशु गदाम् चिच्छेद चण्डिका खड्गेन शितधारेण स च शूलम् समाददे शूलहस्तम् समायान्तम् निशुम्भममरार्दनम् हृदि विव्यादशूलेन वेगाविद्धेन चण्डिका भिन्नस्य तस्य शूलेन हृदयान्निःसृतोपरः महाबलो महावीर्यः तिष्ठेति पुरुषो वदन् तस्य निष्क्रामतो देवि प्रहस्य स्वनवत्ततः शिरश्चिच्छेद खड्गेन ततो सावपतद्भुवि ततः सिंहश्चकादोग्र दंष्ट्राक्षुण्ड शिरोधरान् असुरांस्तांस्तथा काली शिवदूती तथा परान् कौमारी शक्तिनिर्भिन्नाः केचिन्नेषुन्महासुराः ब्रह्माणी मन्त्रपूतेन तोयेनान्ये निराकृताः माहेश्वरी त्रिशूलेन भिन्नापेतुस्तथा परे वाराही तुण्डघातेन केचिच्छूर्णीकृता भुवि खण्डम् खण्डम् च चक्रेण वैष्णव्यादानवाकृताः वज्रेण चैन्द्रीहस्ताग्र विमुक्तेन तथा परे केचिद्विनेशुरसुराः केचिन्नष्टामनाहवात् भक्षिताश्चापरे काली शिवदूती मृगाधिपैः